सन्ति, तथापि मङ्गलाचरणं भवेत्। आं महोदय, कः करिष्यति? अद्यतनं मङ्गलाचरणं कर्तुम् अहं श्रीमन्तं परमानन्दकुमारमहोदयं निवेदयामि। एषः महोदयः विनोबाभावे-विश्वविद्यालये शोधछात्रः सम्प्रति अस्ति। महोदयः कुर्वन्तु। परमानन्दमहोदयः कुर्वन्तु मङ्गलाचरणम्। परमानन्दमहोदय, भवतां म्यूट् अस्ति, अन्म्यूट् कृत्वा मङ्गलाचरणं कुर्वन्तु। तस्य म्यूट् अस्ति। आमाम् अभवत्। विष्णोर्माया भगवती यया सम्मोहितं जगत् इंद्रः स्वपापेन विहिंसितः खलः साधु समत्वेन विद्मया विमुच्यते। नमो नमः गुरुदेव। आम्, इतः परम् अहं महोदयं सादरं निवेदयामि यत् अद्यतनं कक्षां स्वीकुर्वन्तु इति। महोदय, वस्तुतः अनेन परमानन्देन श्रीराजविजयस्य प्रथमनिःश्वासे पङ्क्तिद्वयम् अस्ति प्रारम्भे, तस्यैव उच्चारणम् एषः कृतवान् अस्ति। तत्र प्रथमा पङ्क्तिः तु निश्चयेन मङ्गलाचरणात्मकम् अस्ति। विष्णोर्माया भगवती यया सम्मोहितं जगत्, तथापि अत्र नमः इत्यादिकं किमपि नास्ति। अस्तु, तथापि भवेत्, परन्तु द्वितीया पङ्क्तिः या अस्ति सा भिन्ना पङ्क्तिः अस्ति। द्वयोः मध्ये तारतम्यं नास्ति। तत्र अस्ति किम्, इंद्रः स्वपापेन विहिंसितः खलः साधु समत्वेन भयात् विमुच्यते। वस्तुतः अस्ति किम्, यत् पंडित अंबिकादत्त व्यासः शिवराजविजयस्य रचनां कृतवान् अस्ति। द्वादशसु उल्लासेषु तत्र त्रयः विरामाः सन्ति। सम्पूर्णस्य शिवराजविजयस्य भावः अस्ति यत् विष्णोः या माया भवति, विष्णोर्माया भगवती यया सम्मोहितं जगत्, यया सर्वं जगत् सम्मोहितम् अस्ति। अधुना अस्माभिः वेदांत दर्शनानुसारं मायायाः विवेचनं कृतम् अस्ति। तर्हि सम्पूर्णे शिवराज विजये यः भावः अभिव्यक्तः अस्ति, तस्य अभिव्यञ्जनम् अनेन वाक्येन भवति। अद्वितीयं यद् वाक्यमस्ति, हिंस्रः स्वपापेन विहिंसितः खलः साधु समत्वेन भयात् विमुच्यते, तेन वाक्येन अथवा तया पंक्त्या प्रथम निःश्वासे या कथा वस्तु अस्ति तस्य ज्ञानं तेन जायते। अतएव इदं मङ्गलाचरण रूपेण न भविष्यति इति अहं मन्ये। परन्तु विष्णुः माया अस्ति, विष्णु शब्दस्य उच्चारणं भवतु नाम। अद्य तु विष्णोः दिनम् अस्ति, अद्य हरिशयनी एकादशी अस्ति। अद्य हरिः विष्णुः शयनार्थं गमिष्यति। चतुर्मासानन्तरं पुनः देवोत्थान एकादश्यां छठ अनन्तरं या एकादशी भवति, तस्याम् एकादश्यां सः जागृतो भविष्यति। अतएव अद्य विष्णुः दिनमस्ति, अतएव विष्णुः नाम अस्माभिः श्रुतं, इदमेव मङ्गलार्थकमस्ति। अस्तु, सम्प्रति अद्य प्रभृति दशरूपकस्य पाठः।
अधुना पर्यन्तम् अस्माभिः किं दिनचतुष्टयं दिनत्रयं जातं। जातमस्ति, चतुर्थं दिनम् अस्ति। तर्हि तृतीयदिवसे तु मङ्गलाचरणात्मकं यदस्ति षट् श्लोकाः आसन् तेषां विषयविवेचनं जातमासीत्। सम्प्रति अधुना दशरूपके किम् उक्तमस्ति तस्य प्रतिपादनं जायते। मङ्गलाचरणात्मकेषु श्लोकेषु धनञ्जयेन उक्तमस्ति यत् नाट्यस्य अथवा दशरूपकस्य अहं विवेचनं दशरूपके करिष्यामि इति। तर्हि एषा प्रतिज्ञा अस्ति। तर्हि किं नाम नाट्यं? सर्वप्रथमम् एषः प्रश्नः आगच्छति यत् भवान् नाट्यस्य विवेचनं करिष्यति तर्हि नाट्यं किम्? एतदर्थम् एषः कथयति अवस्थानुकृतिर्नाट्यम्। अवस्थायाः अनुकरणम् एव नाट्यम्। अवस्था का स्थिति कस्यापि स्थितेः वर्णनम् अवस्थायाः वर्णनम्। यथा अहम् अधुना भवतः सम्मुखम् उपस्थितोऽस्मि, यदि कोऽपि मम अनुकरणम् इत्थं कुर्यात् यत् महोदयः इत्थं वदति तदनुकरणं भविष्यति, तन्नाट्यं भविष्यति। अर्थात् कस्यापि अवस्थायाः अनुकरणम् एव नाट्यम्। अतएव अनुकरणम् एतस्मिन् विषये भरतमुनिना उक्तमस्ति नाट्यं लोकवृत्तानुकरणम्। तत्र तेन उक्तमस्ति लोकवृत्तानाम् अनुकरणम्। लोके या घटना भवन्ति तासां यदि कोऽपि अनुकरणं कुर्यात् तन्नाट्यम्। अतएव किमपि अनुकरणं तत्र अनुकरण शब्दः यः आगतः अस्ति, वस्तुतः अनुकरण शब्दः अस्माकं भारतेन दत्तः अस्ति, परन्तु बहु पूर्वं यः अरस्तुः जातः अस्ति। परन्तु अहं तु मन्ये यत् अरस्तोः कालः पश्चात् अस्ति। सः कथयति आर्ट इज इमिटेशन। तर्हि सः कथयति यत् सर्वाः कलाः अनुकरणं सन्ति। कलानां विवेचनं भिन्न भिन्न दृष्ट्या भिन्न भिन्न प्रकारेण अस्ति, परन्तु कलायाः विवेचनविषये यथा वात्स्यायनेन षोडशकलानां विवेचनं कृतमस्ति सः विषयः अतीव प्रसिद्धः अस्ति। तर्हि चतुष्षष्टिः तर्हि चतुष्षष्टिः कलाः तत्र विवेचिताः सन्ति। अस्तु, अरस्तुना उक्तमस्ति कलाः अनुकरणं सन्ति, परन्तु सः विषयः भिन्नः। अत्र अस्ति किम् अवस्थानुकृतिः नाट्यम्। अवस्थायाः अनुकरणं नाट्यमस्ति। अर्थात् कस्याः अपि अवस्थायाः यदि कोऽपि तद्वत् आचरणं करोति तदेव नाट्यम् इति। एतस्मिन् विषये एव भरतः कथयति लोकवृत्तानुकरणं नाट्यम्। तर्हि लोकवृत्तान् एव अवस्था इति। तत्र लोकवृत्ति इति शब्देन अस्ति, अत्र अवस्था इति शब्देन अस्ति। इत्थं ये नटाः भवन्ति, अभिनेतारः भवन्ति,
ते रङ्गमञ्चोपरि यथा प्रदर्शयन्ति तत्सर्वं वास्तविकं न भवति, परन्तु तत्तु सर्वम् अनुकरणं भवति। परन्तु यह अभिनेता, यह नटः यावत् सिद्धः भवति सः तादृशः उत्कृष्टः अभिनेता कथ्यते। तस्मिन् समये यदि भवन्तः कथयिष्यन्ति यत् पश्यतु केन प्रकारेण अभिषेक बच्चनः अमिताभ बच्चनः अनुकरणं कृतवान् अस्ति, तर्हि नाटकं समाप्तं। तस्मिन् समये एषः विषयः कदापि आगमिष्यति, साधारणीकरणस्य एषः विषयः अस्ति। तदा वस्तुतः वयं तस्मिन् समये विस्मरामः यत् एषः कोऽपि अभिनेता अस्ति, तस्य रोदनम् अस्माकं कृते सत्यवत् प्रतीयते। यद्यपि सः रोदनं किं करोति, वास्तविकं रोदनं करोति किं न। कथ्यते यत् ग्लिसरीन् नेत्रयोः मध्ये कृत्वा सः रोदनं करोति, परन्तु अस्माकं कृते तत् रोदनम् अस्ति। तर्हि अवस्थानुकृतिर्नाट्यं स्पष्टं जातं यत् अवस्थायाः यत् अनुकरणं भवति तदेव नाट्यम् इति। अग्रे उक्तमस्ति रूपं दृश्यतयोच्यते। दृश्यतया, यतोहि तस्य दर्शनं भवति, अवलोकनम् अस्माभिः क्रियते, अत एव तत् रूपम् इति। अर्थात् नाट्यं किम्? रूप शब्द एव कन् प्रत्यये कृते रूपकं, रूपक शब्दः भविष्यति। यथा बालक इति शब्दः बहु प्रसिद्धः, परन्तु बालः न प्रयोगे नास्ति। परन्तु बाल शब्दे एव कन् प्रत्यये कृते स्वार्थे कन् भवति, कन् प्रत्यये कृते बालकः शब्दः भवति। तथैव रूपकः अथवा रूपकम् इति शब्दः भविष्यति, परन्तु रूप शब्दे नैव तु रूपकः अस्ति, अतएव रूप अपि वक्तुम् उच्यते। तर्हि रूपं दृश्यतयोच्यते, दृश्यतया इदं रूपं कथ्यते। अर्थात् नाट्ये यत् दृश्यं वस्तु अस्माकं सम्मुखं भवति तत् एव रूपम् इति। अधुना परिवर्तनं जातमस्ति। अधुना रेडियो नाटक अपि नाटक अस्ति, तस्य तु दर्शनं न भवति, न भिन्ना विषयः। अस्तु, तर्हि रूपं दृश्यतयोच्यते, दृश्यतया नाट्यम् एव रूपम् इति। रूपमपि नाट्यस्यैव भिन्नं नामकरणम्। अत एव अग्रे कथयति रूपकं तत्समारूपात्। तत्समारूपात् करणस्य समारूपः भवति। कुत्र भवति? नटेषु। नटेषु यदा आरोपः क्रियते तदा तन्नाट्यं जायते। अतएव रूपकं तत्समारूपात्, तस्य समारूपः भवति। अर्थात् सः आरोपिता क्रिया। लक्षणविषये अस्माभिः ज्ञातमस्ति, मुख्यार्थपादे तद्योगे यया नियोऽर्थः प्रतीयते रूढे प्रयोजनाद्वासौ लक्षण आरोपिता क्रिया। यदि आरोपिता क्रिया भवति या वास्तविकी क्रिया न भवति, आरोपिता जायते। अर्थात् नाट्येषु या क्रिया भवति
ऐसा आरोपित किया। नटेषु वयम तस्याः अवस्थायाः आरोपणं कुर्मः। इदं रूपकं तत्समारोपात्। अत्र रूपकम् इति शब्दः यः अस्ति, रूपकम् अलङ्कारः अपि अस्ति, तत्रापि इत्थमेव अस्ति। तत्र किं रूपकस्य किं लक्षणमस्ति कथयिष्यति? कार्यप्रकाशे अस्ति रूपकं तत्सभा रूपकम् अस्ति तो उपमानोपमेयो। रूपकम् अभेदो या उपमानोपमेयो। तर्हि तत्रापि एषः एव भावः भवति। अस्तु, तर्हि अत्र रूपकं किमस्ति? यत् तत्र समारोपः भवति, अतएव नमन रूपकं तत्समारोपात्। अधुना नाट्यविषये एकः महत्वपूर्णः विषयः उच्यते यत् दशधैव रसाश्रयम्। इदं रसाश्रयं भवति, नाट्यं रसाश्रयं भवति। अर्थात् रसः निश्चयेन नाट्ये स्यात्, रसेनैव आश्रितो भूत्वा नाट्यं जायते। अतएव दशधैव, अतएव दशधा एव भविष्यति। नाट्यस्य विविधा रूपा भवितुम् अर्हन्ति, परन्तु दशविधेषु एव रसस्य अवस्थितिः भवति। अतएव दशधैव, अर्थात रूपकस्य दश एव भेदाः भविष्यन्ति। कथं? यतोहि तत्र रसाश्रयता भवति। रसेन आश्रितो भवति, अतएव दश एव प्रकाराः भविष्यन्ति। वस्तुतः अत्र दशधैव रसाश्रयम् इति पदेन प्रतीयते यत् उपरूपकेषु अष्टादश भेदाः सन्ति। वस्तुतः उपरूपकानां भेदाः अनन्ताः सन्ति। भिन्न भिन्न द्वारा ये नाट्यशास्त्रकाराः सन्ति, ते भिन्न भिन्न द्वारा उपरूपकानां भेदानां विवेचनं कुर्वन्ति, परन्तु मेलनं कृत्वा अष्टादश भेदाः अधुना स्वीकृताः सन्ति। तर्हि अष्टादश भेदेषु यत् तत्रापि तु अभिनयः अस्त्येव, परन्तु सः अभिनयः रसाश्रितः न भवति। अतएव रसाश्रितेषु अभिनयेषु दश एव प्रकाराः भविष्यन्ति। इदमेव अत्र धनञ्जयेन उक्तम् अस्ति यत् दशधैव रसाश्रयम्। अनेन प्रकारेण एका कारिका समाप्ता भवति। अस्यां कारिकायां, कारिका का श्लोकः शास्त्रेषु यः श्लोकः भवति सा कारिका। तर्हि तत्र चत्वारः पादाः सन्ति। तर्हि प्रथमे पादे अस्ति अवस्थानुकृतिर्नाट्यं, द्वितीये पादे अस्ति रूपं दृश्यतयोच्यते, तृतीये पादे अस्ति रूपकं तत्समारोपात्, अन्तिमे पादे दशधैव रसाश्रयम्। अनेन प्रकारेण प्रारंभिके स्थले धनञ्जयेन किं भवति नाट्यं, तत्र कीदृशं तस्य रूपं भवति, अस्य विवेचनं कृतम् अस्ति। अधुना दशधैव
रसाश्रयमिति आगतम् तर्हि ते दश के भेदा एषः प्रश्नः आगमिष्यति। अत एव अग्रिमायां कारिकायां अर्थात् अग्रिमे श्लोके सः तेषां दश रूपकाणाम् उल्लेखं करोति। नाटकं सप्रकरणं बाणः प्रहसनं हिमः व्यायोग समवकारो विध्यङ्के मृगा इति। नाटकं प्रकरणं बाणः प्रहसनं हिमः व्यायोगः समवकारः वीथि अंक इहामृगश्च। तर्हि एते दश भेदा रूपकस्य सन्ति। अत्र प्राय सर्वे अत्र ये उल्लिखिताः सन्ति तेषां नाम तु ज्ञातमस्त्येव। एतस्मिन् विषये सम्प्रति अहं किमपि न वदामि, यतोहि एतस्य विवेचनं तु अग्रे भविष्यति तदा पुनः एकवारं कदापि कथयिष्यामि, अग्रे वदामि। केवलम् अत्र नामोल्लेखः अस्ति। अस्तु, अन्यद् भावाश्रयं नृत्यं। नाट्यं तु अभवत्। नाट्यं किम्? तर्हि अवस्थान्विकृतं नाट्यम्, अवस्थायाः अनुकरणमेव नाट्यम्। तथैव एकं वस्तु भवति नृत्यम् इति। वस्तुतः नृत्यं यत् भवति तत् नाट्येन भिन्नमस्ति। नृत्यं भवति सङ्गीते। सङ्गीतस्य लक्षणमस्ति नृत्यं गीतं च वाद्यं च त्रयं सङ्गीतमुच्यते। यदि सङ्गीतं वयं कथयामः तदा नृत्यमपि आगच्छति, गीतमपि आगच्छति, वाद्यमपि आगच्छति। नृत्यं गीतं च वाद्यं च त्रयं सङ्गीतमुच्यते अथवा त्रयं सङ्गीतकमुच्यते इत्यादि विद्यं प्राप्यते। संगीतम् एव संगीतकम्। तर्हि तेषु संगीतेषु प्रथमं तत्त्वं भवति नृत्यम् इति। तत्र प्रश्नः जायते, नाट्यं यदस्ति तथैव नृत्यमपि अस्ति, तर्हि नाट्यनृत्ययोः कः भेदः? एतदर्थम् अत्र उच्यते यत् अन्यत् भावाश्रयं नृत्यम्। नृत्यं यद् भवति तत् किं भवति? भावाश्रयं भवति। भावस्य आश्रयं स्वीकरोति। रसः किम्? तस्मिन् विषये भरतमुनेः यत् सूत्रमस्ति तत् प्रायः भवन्तः सर्वे जानन्ति। विभावानुभाव व्यभिचारी भावात् रस निष्पत्ति। अर्थात विभावेन अनुभावेन व्यभिचारी भाविना च व्यक्तः अभिनवगुप्त दृष्ट्या स्थायी भावः एव रसः। अत्र स्थायी भाव शब्दः नास्ति। विभावानुभाव व्यभिचारी भाव व्यभिचारी संयोगात् रस निष्पत्ति, अत्र स्थायी भाव से चर्चा नास्ति, परंतु वस्तुतः स्थायी भाव एव रसः भवति। कथं स्थायी भाव रसः जायते? विभावेन अनुभावेन व्यक्तः संचारिणा तथा इत्यादि रूपेण काव्य प्रकाशे कारिकाद्वये विस्तरेण उक्तमस्ति, प्रायः सर्वे जानन्ति। तर्हि अत्र भावाः उक्ताः सन्ति। तेषु
विभावः भवति, विभावे अपि विभावस्यापि द्वौ भेदौ, आलम्बन विभावः उद्दीपन विभावश्च, पुनः अनुभावः, पुनः व्यभिचारी भावः। तदा एवै मिलित्वा यः स्थायी भावः भवति सः अपि भावः एव। तर्हि स्थायी भावः रसतां प्राप्नोति। अतएव भावः भिन्न, भावानां समाहारेण रसः जायते, परन्तु नृत्ये किं भवति, भावाश्रयत्वं भवति, रसाश्रयत्वं न भवति। भेदः। नृत्यं किं, नाट्यं किं। नाट्यं भवति रसाश्रय, नृत्यं भवति भावाश्रय। तत्र वस्तुतः भवति नाट्येषु किं भवति, वाक्यार्थस्य स्थितिः भवति, अत्र पदार्थस्य स्थितिः भवति, पदार्थाभिनयः भवति, तत्र वाक्यार्थाभिनयः भवति। अनेन भेदः अस्ति। इत्थं भेदाः सन्ति। तत्र नाट्यं भवति, नाट्ये नाट्यमस्ति, अत्र नृत्यमस्ति। अस्तु, अधुना नृत्यम् इत्यस्य विवेचनं तु जातं। किमस्ति तत्र, नृत्यं भावाश्रयं भवति, भावस्य आश्रयम्, अर्थात् पदार्थस्य आश्रयः, तत्र पदार्थस्य अभिनयः तत्र भवति। अग्रे भवामः तदा पुनः आगमिष्यति। एकः अन्यः शब्दः अत्र आगच्छति, नृत्यं ताललयाश्रितम्। भवत्सु कोऽपि एतादृशः अपि भवेत्, यः दशरूपकं न पठितवान् अस्ति अथवा एकस्मिन् विषये विस्तरेण न जानाति, तस्य कृते अयं नूतनः कोऽपि शब्दः अस्ति। न हि सर्वे न जानन्ति। महोदय कथयति अत्र उपविश्य यत् सर्वे जानन्ति। कोऽपि अच्छा स्वयमेव कोऽपि उच्येत यत् नृत्य शब्दं कोऽपि अधुना पर्यन्तं न श्रुतवान् अस्ति इति कथयतु। यः न श्रुतवान् अस्ति अधुना पर्यन्तं। नृत्यं न, नृत्यं डबल त। अधुना पर्यन्तं सर्वे मौनाः सन्ति। अहमेव भवतु, तर्हि तु भवन्तः सर्वे जानन्ति। तर्हि अत्र अस्ति किं, कोऽपि यथा अस्ति तत्र वेताल पंचविंशत्यां यत् यदा मौन भंगः जायते तदा पुनः वेताल डाल पर तथा नाभवत्। अस्तु, तर्हि सर्वे मौनम् अवलम्बितवन्तः। अस्तु, तर्हि नृत्यं किमस्ति, भावाश्रयं नृत्यं, परन्तु ताललयाश्रयं नृत्यं। नृत्यं ताललयाश्रयं। ताललय विषये अहमपि किञ्चित् जानामि। अत्र अस्माकं मध्ये मधुलिका वर्मा अस्ति, सा सङ्गीतस्य ज्ञाता अस्ति, अतः एव सा सम्भवतः भूयात्। तस्याः पुत्री तु नृत्ये बहु गायने गायने अपि नृत्ये अपि बहु भारत स्तरीया जाता अस्ति। एषा अपि सङ्गीतं जानाति। अस्तु, तर्हि अत्र अस्ति यत् नृत्यं यत् भवति, नृत्यं तद् भवति भावाश्रयम्।
नृत्यं यद् भवति तत्र तालः लयश्च। ताल इति शब्दस्य उल्लेखम् अहं कृतवान् आसम्। ताण्डव्यस्य ता, लास्यस्य ल इदं स्वीकृत्य कुत्रापि मया पठितमस्ति। ताल शब्दस्य निर्माणम् अभवत्। तालं दीयते मध्ये मध्ये। तर्हि गीतेष्वपि तालस्य आवश्यकता भवति, नृत्येष्वपि तालस्य आवश्यकता भवति, परन्तु नृत्ये अस्य वैशिष्ट्यम् अस्ति। अल्लयः द्रुत मन्द्र विलम्बित इत्यादि रूपेण लयाः भवन्ति। नाहम् एतस्मिन् विषये किञ्चित् विस्तरेण जानामि, सङ्गीतस्य एषः विषयः अस्ति। परन्तु द्वयोः मध्ये कः भेदः अस्ति अस्य विवेचनम् अहं कर्तुम् इच्छामि। किमस्ति नृत्यं, किमस्ति नृत्यं? प्रायः 250 वर्षपूर्वम् अनेके भवत्सु तद्वयपर्यन्तं न प्राप्ताः सन्ति। अहं तस्मिन् समये एमए कक्षायां पटना विश्वविद्यालये छात्रः आसम्। पाटलिपुत्रे दशहरा काले अथवा दुर्गा पूजायाः काले सम्पूर्णे पाटलिपुत्रे यत्र तत्र भारतस्य ये महान्तः संगीतज्ञाः भवन्ति स्म तेषां कार्यक्रमः भवति स्म। अहं पटना विश्वविद्यालये पार्श्वे एव गोविन्दपुत्र रोड मध्ये निवसामि स्म। यत्र निवसामि स्म तत्रैव सर्वाधिकः महत्वपूर्णः संगीत कार्यक्रमः भवति स्म। एकस्यां रात्रौ प्रायः 3 सार्धत्रिवादने एकः आसीत् गोदई महाराज इति तबलावादकः, पंडित सामता प्रसाद। तस्य तबलावादनम् आसीत्। पुनश्च एका कोलकातातः आगता आसीत्, कल्पना बनर्जी सम्भवतः तस्याः नाम आसीत्। सा नर्तकी आसीत्। द्वयोः मध्ये जुगलबंदी जायमाना आसीत्। यथा एषः तबला मध्ये तालं ददाति स्म तथैव सा पादयोः तालं ददाति स्म। पश्चात् एषः उक्तवान् गोदई महाराज यत् अहं केवलम् एकेन हस्तेन करोमि, भवती एकेन पादेन करोतु। सा कृतवती। पश्चात् सा उक्तवती यत् अधुना अहं वामपादेन करोमि, भवन्तः वामहस्तेन तबलावादनं करोतु। गोदई महाराजः सः प्रणिपातं कृत्वा उक्तवान् इत्थं न करिष्यामि। तर्हि इदं यत् कार्यमासीत् तत् तालम् आसीत्, अत्र भावः नासीत्। यद्यपि नृत्येषु कालियामर्दन नृत्यमस्ति, तत्र कोऽपि भावः अस्ति, परन्तु जुगलबंदी मध्ये अथवा केवलं कोऽपि तबलावादनं करोति, तत्र तस्य आवश्यकता नास्ति। तर्हि यत्र केवलं ताल लय भविष्यति तत् नृत्यम् अस्ति। यदि भावः तत्र विराजते तत्र नृत्यम् अस्ति। एव भावाश्रयं नृत्यं, ताललयाश्रयं नृत्यम् अभवत्। अस्तु, तर्हि नृत्यं ताललयाश्रयम्। वस्तुतः नृत्यस्यापि आवश्यकता नाट्येषु भवति, अर्थात रसरूपकेष्वपि यत्र तत्र अस्य आवश्यकता भवति। मालविकाग्निमित्रे
वयं पश्यामः यत् मालिकया यत् नृत्यं भवति अथवा अन्यासामपि नृत्यं भवति तर्हि नृत्यस्य आवश्यकता नाटकेष्वपि नाटककाराः योजितवन्तः सन्ति, परन्तु सर्वत्रापि नृत्यस्य आवश्यकता न भवति इति। तथैव नृत्यं वा नाटकेषु अथवा रूपकेषु प्रसङ्गतया आगन्तुं शक्नोति, परन्तु आवश्यकं न भवति। परन्तु नृत्ये वा अभिनयस्य आवश्यकता वस्तुतः अभिनयमपि कृत्वा नृत्यं भवति, सः भिन्नः विषयः अस्ति। अस्तु, तर्हि नृत्यं भावाश्रयं नृत्यं ताललयाश्रयम्। एतस्मिन् विषये एव अग्रे उक्तमस्ति, आद्यं पदार्थाभिनयः मार्गोद्देशी तथा परम्। आद्यं पदार्थाभिनय, तो अहं तु उक्तवान् एव यत् नृत्यं किं भवति, नृत्ये पदार्थाभिनयः भवति। सः विषयः अत्र धनञ्जयेन उक्तः अस्ति। आद्यं पदार्थाभिनय मार्गः देशी तथा परम्। परम अर्थात नृत्ये मार्गी भवति तथा देशी भवति। देशी इति शब्दः बहु प्राचीनः। देशी शब्दः तु भविष्यत्येव, परन्तु संगीते देशी इति शब्दः अस्माभिः अधुना श्रूयते। मम मनसि जातम् आसीत् यत् एषः विषयः एषः शब्दः पश्चात् आगतः अस्ति। न, धनञ्जयेन प्रायः 10वीं-11वीं शताब्द्याम् एषः जातः अस्ति। तस्मिन् समये देशी इति शब्दः आसीत्। तर्हि नृत्यस्य भेदद्वयं भवितुमर्हति, मार्ग देशी तथा देशी। अस्तु, अत्र विवेचनं समाप्तम्। अस्य विवेचनं तु आवश्यकता नास्ति, नाट्यस्य विवेचनं वस्तुतः करणीयम् आसीत्, परन्तु नाट्यस्य विवेचनक्रमे तत्र नृत्यस्यापि तेन विवेचनं विहितमस्ति। अधुना अग्रे अस्ति, मधुरोद्धत भेदेन तद्वयं द्विविधं पुनः लास्य तांडव रूपेण नाटकाद्युपकारकम्। अधुना अस्ति यत् नाट्यस्य उपकारकत्वेन मधुर उद्धत भेदेन तद्वयं द्विविधं पुनः। तद्वयं, द्वयम् अर्थात् नृत्यमपि नृत्यमपि द्विविधं भवति। ताण्डव लास्य भेदेन नृत्यमपि द्विविधं भवति। नृत्यस्यापि भेदः ताण्डव लास्यं च, नृत्यस्यापि भेदः ताण्डवं लास्यं च। तर्हि मधुरोद्धत कीदृशं भवति, मधुर उद्धत भेदेन। लास्यं मधुरं भवति, पुनः ताण्डवम् उद्धतं भवति। तर्हि मधुरोद्धत भेदेन तद्वयं द्विविधं पुनः लास्य ताण्डव रूपेण। मधुर नाट्यं यद् भवति तस्य संज्ञा अस्ति लास्यम्। उद्धतं नाट्यम् अथवा उद्धतं नृत्यम् अथवा नृत्यम् अस्ति, तस्य नाम अस्ति ताण्डवः इति। परन्तु भावपि नाटकाद्युपकारकम्। नाट्यस्य कृते उपकारके स्तः द्वावपि। अर्थात् नाट्यं यद्यपि रसाश्रयं भवति, अभिनयाश्रयं भवति, अथवा अनुकरणात्मकं भवति, परन्तु तत्र नृत्यस्यापि आवश्यकता भवितुमर्हति,
नृत्यस्यापि आवश्यकता भवितुमर्हति। अतएव नृत्यं नृत्यञ्च द्वे अपि उपकारके स्तः। कस्य? नाट्यस्य। अर्थात नाट्यस्य कृते नृत्यमपि भवितुमर्हति, नृत्यमपि भवितुमर्हति। पुनश्च नृत्य नृत्ययोः कृते यः भेदद्वयमस्ति, लास्यं ताण्डवं च, द्वयोः आवश्यकता भवितुम् अर्हति। अब एतावत् पर्यन्तं सामान्यतया विवेचनं जातम्। चिन्तयतु यत् सम्प्रति प्रथमे प्रकाशे यदुक्तमस्ति तस्य विवेचनम् आरभते। इदं वाक्यम् अथवा एषः वाक्यांशः बहु प्रसिद्धः अस्ति। किमस्ति? वस्तु नेता रसस्तेषां भेदकः। अधुना अस्ति किं यत् 10 रूपकाणि जातानि, 10 रूपकाणां चर्चा अस्माभिः प्राप्ता अस्ति। नाटकं सप्रकरणम् अर्थात् स त्यजतु, तत्र तु श्लोकानुरूपं पादपूर्णार्थकं स इति शब्दः अस्ति। वस्तुतः नाटकं प्रकरणं, सप्रकरणम् अर्थात् सप्रकरणं न भवति प्रकरणं। तर्हि नाटकं प्रकरणं बाणां संवकारः द्वितीयः मृगाङ्क इत्यादयः ये व्यायोग संवकाराः ये सन्ति, तेषु भेदकतत्त्वं किं भविष्यति? रूपकस्य कः भेदः नाटकम् अस्ति, कः भेदः प्रकरणम् अस्ति, कः भेदः समवकारः अस्ति, कः भेदः प्रहसनम् अस्ति, अस्य भेदनिर्धारणं कथं भविष्यति? एतदर्थमेव धनञ्जयेन उक्तमस्ति वस्तु नेता रसः तेषां भेदकः। वस्तुतः वयं कस्यापि नाट्यस्य नाटकग्रन्थस्य अथवा दृश्यकाव्यस्य यदा समीक्षणं कुर्मः, विवेचनं कुर्मः, अनुशीलनं कुर्मः, तदा एते त्रयः एव विषयाः ज्ञायन्ते। वस्तु नेता रसः। वस्तु अर्थात कथा वस्तु, कथानकम्, इतिवृत्तम्, वृत्तम्, एते सर्वेपि शब्दाः समानार्थकाः। प्लॉट कंस्ट्रक्शन आङ्ग्लभाषायां यदि कथयामः तर्हि प्लॉट इति भविष्यति वस्तु इत्यस्य। वस्तु अर्थात कथा वस्तु, कथानकम्, इतिवृत्तं, वृत्तं वा। एतदर्थं मया एकः अन्यः शब्दः प्राप्तः आसीत्। सः शब्दः बहु रोचकः प्रतीतोऽभवत्। अतएव अहं तं शब्दं स्वीकृतवान् अस्मि। यह मया उक्तम् आसीत्, यह नहीं परह्यः, यत् विंश शताब्द्याम् एकः नाट्यशास्त्रकारः जातः सीताराम चतुर्वेदी महोदयः। सीताराम चतुर्वेदी महोदयः यत्
नाट्यशास्त्रीयं ग्रन्थं प्रणीतवान् अस्ति। तस्य कोऽपि नाम कथयिष्यति? अहं परह्यः उक्तवान् आसम्। स्मरणे नास्ति। अभिनव नाट्यशास्त्रं भारती सम्भव महोदय, अभिनव नाट्यशास्त्रम्। सीताराम चतुर्वेदी अत एव स्वकीयं नाम कथयति। अभिनव भरतः। भारती जी, अभिनव भरत पप्पू कुमारः पूर्वम् उक्तवान् भो। तर्हि अभिनव भरतः यः सीताराम चतुर्वेदी महोदयः अस्ति, तस्मिन् विषये अहम् उक्तवान् आसम्। तस्य बहु दुःखप्रदं निधनं जातमासीत्। तस्मिन् समये वह 100 वर्ष कार एक्सीडेंट मध्ये तस्य निधनं जातमासीत्। तर्हि तेन वस्तुनः विषये, कथावस्तुनः नाम दृष्ट्या तेन एकं तत्त्वम् उल्लिखितमस्ति। यथा अहं उक्तवान्, वस्तु, कथावस्तु, कथानकम्, इतिवृत्तं, वृत्तम् इत्यादि रूपेण एतानि सर्वाणि नामानि सन्ति वस्तुनः। तत्र एषः संविधानक इति शब्दस्य उल्लेखं कृतवान्। अत एव यदा अहं डीलिट् इत्यस्य कृते शोधकार्यार्थम् उत्सुकः जातः, तदा इदमेव पदम् अहं स्वीकृतवान्। मम डीलिट् इत्यस्य शोधप्रबन्धस्य नाम अस्ति संस्कृत के दार्शनिक नाटकों का संविधानक तत्व। तर्हि संविधानक तत्व अर्थात वस्तु तत्व। तर्हि संविधानक इति शब्दः अपि वस्तुनः एव विवेचनं करोति। अयं शब्दः मह्यम् अतीव अरोचत, अत एव मया एषः शब्दः स्वीकृतः आसीत्। तर्हि अस्य पर्यायरूपेण संविधानकं भवति। तर्हि इत्थम् अर्थः अपि पर्यायवाची कथयतु मधुलिका। किम् अर्थः इति वस्तु कृते पर्यायवाची शब्दः वर्तते। अर्थोपक्षेपक इति नहीं अर्थोपक्षेपकः भिन्नमस्ति। अर्थोपक्षेपकविषये तु आगमिष्यति। अर्थोपक्षेपके अपि अर्थस्य अर्थः भवति कथावस्तु। परन्तु तत्र अर्थोपक्षेपकाः ये भवन्ति, पञ्च अर्थोपक्षेपकाः भवन्ति। विस्कम्भ, प्रवेशक, अंकास्य, अंकावतार, चूलिका च। तर्हि इत्थम् एते विषयः अस्ति। अर्थोपक्षेपकाः भवन्ति, वस्तुषु एव एते सन्ति। एषः विषयः तु आगमिष्यति महोदय। तत्र भविष्यति वस्तुतः अर्थोपक्षेपक अर्थोपक्षेपक इति शब्दः यः अस्ति, सः पूर्णतः वस्तुनः विवेचनं न करिष्यति। तथा वस्तुनः कृते अर्थोपक्षेप शब्दः पर्यायरूपेण न भविष्यति। अर्थोपक्षेपकाः भवन्ति तथा वस्तुनि एते प्रकाराः सन्ति। तथा वस्तुनः एते पञ्च प्रकाराः सन्ति। परन्तु अर्थोपक्षेपक कथा वस्तु इति अस्ति इति यदा अर्थोपक्षेपकः कृते मतलब उसका हम ये करते हैं तो कहते हैं कथा वस्तु का उपक्षेपक।
ध्वनि नहीं आ रही है सर। नहीं, अर्थोपक्षेपका ये भविष्य कथयतु। अर्थोपक्षेपक में भी जो अर्थ का नहीं, अर्थ है, अर्थोपक्षेपका ये भविष्य अर्थ का अर्थ उपक्षिप्त होता है, विषय उपक्षिप्त होते हैं, है ना? हाँ, उसमें कथा क्या वस्तु की सूचना देने वाला। हाँ, हाँ, तो कथा वस्तु की सूचना देते हैं, कथा वस्तु नहीं ना है। तो अर्थ का मतलब वहाँ भी कथा वस्तु हुआ ना सर। हमने कहा कि संविधान, हाँ, अर्थ का अर्थ हुआ कथा वस्तु, लेकिन हाँ, अर्थोपक्षेपक जब कह दिया तो उपक्षेपक शब्द तो अलग अच्छा है। नहीं, उपक्षेपक नहीं, अर्थोपक्षेपक में जो अर्थ है, अर्थोपक्षेपक को कथा वस्तु का न्यायवादी सूचना देने वाला। नहीं, अर्थोपक्षेपक का नहीं, अर्थ का, वहाँ अर्थ का। हाँ, अर्थ का व्यवहार नहीं है ना? अच्छा, अर्थ का अर्थ हो जाता है, अर्थ का सामान्य अर्थ तो विषय ही है ना? तो उसके तो बहुत तरह के होते हैं। हाँ, अच्छा ठीक है सर, आगे उसको नहीं मानेंगे, केवल अर्थ नहीं होता है ना? तो इसलिए ये संविधानक इति शब्दम अहम अतएव अहम दार्शनिक नाटकानां संविधानक तत्व दृष्ट्या अर्थात वस्तु तत्व दृष्ट्या विवेचनं तत्र कृतवान् अस्मि। अस्तु, तर्हि इत्थं किमस्ति? प्रथमं तत्त्वमस्ति वस्तु, द्वितीयं तत्त्वमस्ति नेता। नेता अर्थात् पात्र। नेता तस्य प्रमुखः भवति, अतएव नेता इति शब्देन तत्र पात्र विवेचनम् इति अस्य अभिप्रायः। नेता इत्यस्य अभिप्रायः पात्र विवेचनम्। अतएव वस्तु इति तत्त्वं प्रथमं, द्वितीयं तत्त्वं पात्र विवेचनं, तृतीयं तत्त्वं रस विवेचनम्। इत्थं नाटकानां यदा वयम् अध्ययनं कुर्मः, नाटकानाम् अथवा दृश्यकाव्यानां यदि वयम् अध्ययनं कुर्मः, तत्र एते त्रयः एव विषयाः मुख्यरूपेण भवन्ति। अतएव धनञ्जयः अत्र कथयति यत् वस्तु नेता रसः एतेषां मध्ये भेदक तत्वरूपेण भवन्ति। अर्थात् रूपके वस्तु कीदृशं भवति, पात्र निरूपणं कीदृशं भवति, रस निरूपणं कीदृशं भवति, प्रकरणे वस्तु तत्त्वं कीदृशं भवति, पात्र निरूपणं कीदृशं भवति, रस निरूपणं कीदृशं भवति, समवाकारे पात्र निरूपणं कीदृशं, वस्तु निरूपणं कीदृशं, रस निरूपणं कीदृशम्, अनेन प्रकारेण रससु मध्ये कथं वस्तु नेता रसानां मध्ये भेदः विराजते, स एव महत्वपूर्णः भवति। अतएव वस्तु नेता रस एतेषां 10 रूपकाणां मध्ये भेदक तत्त्वरूपेण भवन्ति। अनेनैव भिन्नता जायते, यतो हि रूपके नाटकेषु धीरोदात्तः नायकः भवेत्, प्रकरणेषु धीरललितः नायकः भवेत्। केवलं उदाहरणं कथयामि। नाटकेषु शृङ्गारो वीर एव भवेत्, प्रकरणे वीररसस्य नायकः न भवति। इत्थं कृत्वा एतानि त्रीणि तत्त्वानि वस्तुतत्त्वं, नेतृतत्त्वं, रसतत्त्वं च 10 रूपकेषु मध्ये भेदक रूपेण भवन्ति इति धनञ्जयः कथयति। भवतु एतावत्
एव अद्य भवेत्, अग्रे अस्य भविष्यति। यदि केषाञ्चन मनसि कोऽपि प्रश्नः स्यात् तर्हि अधुना पञ्चनिमेषाः सन्ति। गुरुजी अत्र देशी देशी शब्दस्य पुनः व्याख्या किञ्चित् कुर्वन्तु गुरुजी। देशी कस्य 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 शब्दस्य? देशी देशी आं देशी अत्र विवेचनम् अस्ति नहि, वस्तुतः अस्ति किं नृत्यस्य नृत्यस्य च भेदद्वयम् अस्ति। देशी तु कथं देशी भवति, कथं मार्गः भवति, अस्य विवेचनं तस्रूपके नास्ति। संगीतशास्त्रस्य ग्रन्थेषु, संगीतरत्नाकरादिषु अस्य विवेचनं विस्तरेण भविष्यति। अत्र अस्य आवश्यकता नास्ति, केवलम् अत्र उल्लेखः अस्ति। अहं तु पूर्वमेव उक्तवान् यत् संगीतस्य अहं ज्ञाता नास्मि। संगीतस्य इदं तत्त्वम् अस्ति। आं गुरुजी धन्यवादः। यदि मधुलिका कथयति अहं न जानामि। जैसे नागपुरी ये जो डांस होता है, नागपुरी डांस, तो इसमें ताल और लय सिर्फ होता है, इसमें कोई भाव का ये नहीं रहता। तो ये देशी हुआ। और हाँ, और जैसे भरतनाट्यम वगैरह हुआ। नहीं इसमें कह रहे हैं क्या? हाँ हाँ जी सर। नहीं, यहाँ पर कह रहे हैं क्या कि नृत्य भी दो तरह का होता है, देशी और मार्गी, और नृत्य भी दो तरह का होता है। इसके विषय में मैं कुछ भी नहीं बदल सकता। मेरा यह तो विशाल साहित्य है ना। हाँ, ये संगीत का विषय है। तो संगीत शास्त्र के ग्रंथों में इसके विषय में भले मिल सकता है। हाँ, नहीं यहाँ पे जो उसमें जो लिखा है वो उसमें यही कह रहा है कि भाव के जो आश्रित हैं वो मार्ग, मतलब नृत्य जो है वो मार्ग है और नृत्य जो है वो देशी है। नहीं, यहाँ जो दे रहे हैं, यहाँ पर कहा इन्होंने कि बीच में है सर, आचार्य धनंजय के नृत्य एवं नित्य विषय विवेचन को यहाँ पर कह रहे हैं मार्ग कहा जाता है, लायक कहा जाता है। अच्छा, ये दोनों मार्ग तथा मधुर तथा उद्धत भेद से, मधुर और उद्धत भेद से तो, हाँ है ना। तो नृत्य भी दो तरह का और नृत्य भी दो, ठीक है ना। मधुर और उद्धत कहा जाता है। आद्य पदार्थाभिनयो मार्गो देशी तथा परम, है ना। इसमें इंद्रिय और नृत्य की व्याख्या इस प्रकार है। दोनों के प्रथम नृत्य भावादि पदार्थ को अभिनय का नाम है और मार्ग कहा जाता है। दूसरे नृत्य को देशी कहा जाता है। वही हमने कहा कि नृत्य को मार्ग और नृत्य को देशी। जैसे यहाँ पे हम लोग नागपुरी जो नृत्य करते हैं तो वो देशी हो गया, ताल और लय पर होता है सिर्फ, उसमें कोई भाव नहीं होता है। और भरतनाट्यम वगैरह हो गया तो उसमें भाव वगैरह होता है, वो भाव तो वो हो गया, तो वो हो गया मार्ग, वो मार्ग हो गया। अच्छा, नृत्य जो हुआ वह मार्ग है और नृत्य जो है वो देशी है। चलिए, ये स्पष्ट हो गया, बहुत अच्छा। शास्त्रीय संगीत रहित होती देशी। हाँ, शास्त्रीय संगीत रहित ना, शास्त्रीय शास्त्रीयता तो भविष्यति, शास्त्रीयता तो उभयत्र भविष्यति। भविष्यति वा? शास्त्रीयता न भविष्यति, तत्र तत् शास्त्रमस्ति। तदपि तो शास्त्रमस्ति। ये अत्र आदिवासी जनानां मध्ये यत् नृत्यं भवति तत्रापि तु
शास्त्रीय पक्षः अस्ति न न तो अत्र पुस्तके दत्तवान् अस्ति कि नृत्य में कोड़ा गात्र विक्षेप है जो हाँ। ताल लय समन्वित है हाँ। पर शास्त्रीय नहीं है, अतः उसे हाँ। देसी के नाम से पुकारते हैं। तो ठीक है। हाँ, नृत्यम ताल आश्रितम है ना, गात्र विक्षेप केवल है जी लेकिन हाँ वो शास्त्रीय नहीं है कह रहे हैं। हाँ हाँ अत्र पुस्तके लिखितम् अस्ति मम पार्श्वे पुस्तकं वर्तते तत्र यत् व्याख्या अत्र दीयते दत्तवान् अस्ति हिंदी व्याख्या वर्तते हिंदी व्याख्या एवं लिखितम् कस्य अस्ति मम पार्श्वे अस्ति भोलाशंकर व्यासस्य? न श्री गोवर्धन जी शास्त्री तथा श्री प्रोफेसर चंद्रशेखर जी पांडे। अच्छा भवतु। चौखंबा इत्यस्य वस्तुतः अस्ति। सर्वप्रथमा हिंदी टीका भोलाशंकर व्यासस्य अस्ति। ओ भोलाशंकर व्यासः तेन अहं प्रायः 10 दिन पर्यन्तम् एकवारं जबलपुरे आसम्। स अत्र रांची विश्वविद्यालये यथा हिंदी विभागे सिद्धनाथ कुमारः आसीत् लघु तथैव सः आसीत् परन्तु अद्भुतः विद्वान् आसीत् अद्भुत विद्वान् भोलाशंकर व्यासः। सः पूर्व भाषा विज्ञानमपि आगच्छति भाषा विज्ञानस्य पुस्तकं भवति मम पार्श्वे अस्ति। सब भाषा विज्ञान दृष्ट्या संस्कृतस्य भाषा संस्कृत का भाषा शास्त्रीय अध्ययन इति तस्य पुस्तकम् अस्ति बहु उत्कृष्टं। अहं तु तेन सह 10 दिन पर्यन्तं प्रायः निवासं कृतवान् अस्मि। अद्भुतः विद्वान् आसीत्। अरे किं न जानाति स्म। जबलपुरे यदा ते ज्ञातवन्तः कौन कारण अस्ति मुंबईतः अरे नाट्य सूत्रधार नाटककारः अस्ति प्रकाश कारन्त् इति न सः बहु महत्वपूर्णः आसीत्। प्रायः 30 वर्ष 35 वर्ष पूर्वस्य अहं घटनां श्रावयामि। तर्हि प्रकाश कारन्तः यदा श्रुतवान् यत् संस्कृतस्य जनाः अत्र सन्ति सः आगतवान्। तेन बहूनां प्रश्नानाम् आवलिः स्थापिता अस्माकं पार्श्वे। एषः भोलाशंकर व्यासः एव केवलम् उत्तरं दत्तवान्। पुनः एकवारम् इत्थम् अभवत् यत् वैदिक मंत्राणां कोऽपि उच्चारणकर्ता आगतः सर्वेपि वैदिक मंत्राः अपि अस्य स्मरणे आसन्। अरे अद्भुतः। परन्तु अतीव लघुकायः नेपोलियन् वत् वामनः एषः पूर्वं संस्कृते एव आसीत् संस्कृत हिन्दू विश्वविद्यालये आसीत् PHU मध्ये आसीत् एषः पश्चात् हिन्दी विभागे स्वागतवान् आसीत् एषः। तर्हि एतादृशाः विद्वांसः सन्ति। अस्तु इत्थमेव किञ्चित् मध्ये मध्ये भवन्तः अपि कथयन्तु। तेन सौकर्यं भवति तेन मोनोटोनस् न प्रतीयते। भवतु समापयामः अद्य। आं महोदय। कथयतु तर्हि शान्तिमन्त्रं करिष्यन्ति महोदय परमानन्द महोदय। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शान्तिः। इदं तु सर्वे जानन्ति यत् शान्ति शब्दस्य द्विवारम् उच्चारणम् एतदर्थमेव भवति यत् आध्यात्मिक दुःखस्य शान्ति भवेत् आदि भौतिक दुःखस्य शान्ति भवेत् आदि दैविक दुःखस्य च शान्ति भवेत्। एतदर्थमेव त्रिविधानां तापानां शान्त्यर्थम् ओम शान्ति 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 त्रिवारम् उच्यते। अस्तु मिलामः पुनः 5:00 आं महोदय। नमो नमः। नमो नमः। नमो नमः। नमो नमः। प्रणमामि सर जी।
नमामि श्रीमान। नमामि। सुनील कश्यप महोदय।